सादर जैसे राम प्रिय दर्शकों, भगवान सूर्य का यह अत्यंत अद्भुत एवं महाशक्तिशाली स्तोत्र, जिसके नित्य पाठ करने से रोगी रोग मुक्त हो जाता है तथा आयु की कामना वाला दीर्घायु प्राप्त करता है एवं उसके जीवन में सुख शांति पुष्टि तुष्टि और संपूर्ण ऐश्वर्य शक्तियां प्राप्त होंगी। इसलिए नित्य इस स्तोत्र का पाठ करना चाहिए। आइए प्रारंभ करते हैं। उससे पूर्व यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें। श्री सूर्य स्तुति। नमः सूर्य स्वरूपाय प्रकाशात्म स्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहे तवे चैव संध्या ज्योत्स्ना कृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं संजायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जूष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वैच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्री मार्कण्डेय पुराणे सूर्यस्तुतिः। श्री सूर्यस्तुतिः। नमः सूर्य स्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहे तवे चैव संध्या ज्योत्स्ना कृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं संजायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जूष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः
कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः
निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम्। इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता। ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम्। इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता। ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः
स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च
मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं
परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः
त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव
ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः
यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ
त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता ॐ दानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलायेता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः
ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः। श्रीसूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भ्रमता त्वया भ्रमत्याबिद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पष्टं सर्वं सञ्जायते शुचि क्रियते त्वकरैः स्पर्शा जालादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिस्वरूपाय विशुद्धायात्मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यञ्जुष्येतानि चान्यतः सकलानि च सामानि
निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः।